श्रीगुरुभ्यो नमः। हरिविवों सं समिध्युवसे विषन्नग्ने विश्व आज्ञायः एवस्वते समिध्यसे स नो वसूर्या भव संगच्छत्वं संवदत्वं संवो मनांसि जानतां देवाभागं यथा पूर्वहे सन्ध्यानानाम् उपासते समानो मन्त्रः समितिः समानी समानं मनः सह चित्रयेषां समानमन्त्रमभिमन्त्रयेवाह समानेन ॐ हविषः जुहोमि समानीव आकुरुतिः समाना हृदयानि वः समानमस्तु ॐ मनो यथा वः सुसहासति ॐ श्रीगुरुभ्यो नमः। हरिविवों ॐ शान्ति शान्ति शान्तिः।